ॐ श्रौत्रार्हन्ति जणैर्गुणैर्महर्षिभिर्हृदिवन्दोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययार्थ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत्पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 53 पाठः गतपाठः प्रवृत्तः। अस्मिन् 53 पाठे तत्र वयं सर्वादौ तावत् लजि इति धातुं पठितवन्तः। तदनन्तरं नाम अस्य लञ्जयति लञ्जयते इत्यादीनि रूपाणि दृष्टानि। ततः वण्टापि लञ्जापि इत्यपि मतान्तरेण सिद्धं भवति इति पठितं। शाकटायनस्तु अदन्तान् सर्वानपि धातून् तत्र कथयति यत् एतेषां सर्वेषामपि पुक् आगमः भवति इति। ततश्च अग्रे तत्र मिश्रसम्पर्के सङ्ग्रामयुद्धे स्तोमश्लाघायां छिद्रकर्णभेदने अत्र केचन छिद्रकर्णभेदने नाम छिद्रकर्ण इति पृथक् एतद् धातुद्वयं भवति, भेदनार्थे च इदं भवति इति केचन अन्ये कथयन्ति। ततः अन्धदृष्ट्युपघाते अपि च उपसंहारार्थे अपि अयम् अन्ध इति धातुः भवति इति केचन कथयन्ति। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ननु सङ्ग्रामशब्दस्य प्रातिपदिकस्य अकारान्तत्वात् कथमनुदात्तेत्वम् इत्यत आह अकारप्रश्लेषात् इति। सङ्ग्रामशब्दादनुदात्तानुनासिकं पररूपेण प्रश्लिष्य निर्देशात् इति भावः। अससङ्ग्रामत्तेति लुङिचङि सङ्ग्रामशब्दस्य ण्यन्तस्य अङ्गत्वात् ततः प्रागडिति भावः। एतच्च भृशात् सूत्रे कैयटे स्पष्टम् अग्लोपित्वान् नोवधा ह्रस्वः इत्युक्तम्। ततः अग्रे तत्र इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावान् भागः अस्माभिः गते पाठे पठितः अयम् अस्मत्क्रमे तत्र 53 पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे चुरादिप्रकरणस्यास्य चतुष्पञ्चाशः पाठः आरब्धः भवति। अस्मिन् पाठे तदेव यः गतपाठे आरब्धः अस्माभिः धातुः अन्ध इति तद्धातोः रूपाणि अस्माभिः कथनीयानि वर्तन्ते। तत्र लटि एव रूपाणि अस्माभिः उक्तानि सन्ति। इतः अग्रे लिडादिषु रूपाणि तु वक्तव्यानि सन्ति। तत्र लिटि परस्मैपदपक्षे अन्धयाञ्चकार अन्धयाञ्चक्रतुः अन्धयाञ्चक्रुः अन्धयाञ्चकर्थ अन्धयाञ्चक्रतुः अन्धयाञ्चक्र अन्धयाञ्चकार अन्धयाञ्चकर अन्धयाञ्चकृव अन्धयाञ्चकृम भुविलिटि अन्धयां बभूव अन्धयां बभूवतुः अन्धयां बभूवुः अन्धयां बभूविथ अन्धयां बभूवथुः अन्धयां बभूव अन्धयां बभूव अन्धयां बभूविव अन्धयां बभूविम असिलिटि अन्धयामास अन्धयामासतुः अन्धयामासुः अन्धयामासिथ अन्धयामासथुः अन्धयामास अन्धयामास अन्धयामासिव अन्धयामासिम। ततः तत्र आत्मनेपदपक्षे अन्धयाञ्चक्रे अन्धयाञ्चक्राते अन्धयाञ्चक्रिरे अन्धयाञ्चकृषे अन्धयाञ्चक्राथे अन्धयाञ्चकृढ्वे अन्धयाञ्चक्रे अन्धयाञ्चकृवहे अन्धयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे अन्धयिता अन्धयितारौ अन्धयितारः अन्धयितासि अन्धयितास्थः अन्धयितास्थ अन्धयितास्मि अन्धयितास्वः अन्धयितास्मः। आत्मनेपदपक्षे अन्धयिता अन्धयितारौ अन्धयितारः अन्धयितासे अन्धयितासाथे अन्धयिताध्वे अन्धयिताहे अन्धयितास्वहे अन्धयितास्महे। ततः लृटि परस्मैपदपक्षे
अन्धयिष्यति अन्धयिष्यतः अन्धयिष्यन्ति अन्धयिष्यसि अन्धयिष्यथः अन्धयिष्यथ अन्धयिष्यामि अन्धयिष्यावः अन्धयिष्यामः आत्मनेपदपक्षे अन्धयिष्यते अन्धयिष्येते अन्धयिष्यन्ते अन्धयिष्यसे अन्धयिष्येथे अन्धयिष्यध्वे अन्धयिष्ये अन्धयिष्यावहे अन्धयिष्यामहे। लुटि परस्मैपदपक्षे अन्धयतु अन्धयतात् अन्धयताम् अन्धयन्तु अन्धय अन्धयतात् अन्धयतम् अन्धयत अन्धयम् अन्धयानि अन्धयाव अन्धयाम आत्मनेपदपक्षे अन्धयताम् अन्धयेताम् अन्धयस्व अन्धयेथाम् नैव अन्धयताम् अन्धयेताम् अन्धयन्ताम् अन्धयस्व अन्धयेथाम् अन्धयध्वम् अन्धयै अन्धयावहै अन्धयामहै। ततः लङि परस्मैपदपक्षे आन्धयत् आन्धयताम् आन्धयन् आन्धयः आन्धयतम् आन्धयत आन्धयम् आन्धयाव आन्धयाम आत्मनेपदपक्षे आन्धयत आन्धयेताम् आन्धयन्त आन्धयथाः आन्धयेथाम् आन्धयध्वम् आन्धये आन्धयावहि आन्धयामहि। विधिलिङ्गि परस्मैपदपक्षे अन्धयेत् अन्धयेताम् अन्धयेयुः अन्धयेः अन्धयेतम् अन्धयेत अन्धयेयम् अन्धयेव अन्धयेम आत्मनेपदपक्षे अन्धयेत अन्धयेयाताम् अन्धयेरन् अन्धयेथाः अन्धयेयाथाम् अन्धयेध्वम् अन्धयेय अन्धयेवहि अन्धयेमहि। आशीलिङ्गि परस्मैपदपक्षे अन्ध्यात् अन्ध्यास्ताम् अन्ध्यासुः अन्ध्याः अन्ध्यास्तम् अन्ध्यास्ता अन्ध्यासम् अन्ध्यास्व अन्ध्यास्म आत्मनेपदपक्षे अन्धयीशिष्ट अन्धयीषीयास्ताम् अन्धयीषीरन् अन्धयीषीष्ठाः अन्धयीषीयास्थाम् अन्धयीषीध्वम् अन्धयीषीय अन्धयीषीवहि अन्धयीषीमहि। लुङि परस्मैपदपक्षे आन्दिधत् आन्दिधताम् आन्दिधन् आन्दिधः आन्दिधः आन्दिधतम् आन्दिधत आन्दिधम् आन्दिधाव आन्दिधाम आत्मनेपदपक्षे आन्दिदथ आन्दिधेताम् आन्दिधन्त आन्दिधथाः आन्दिधेथाम् आन्दिधध्वम् आन्दिधे आन्दिधावहि आन्दिधामहि। लृङि परस्मैपदपक्षे आन्धयिष्यत् आन्धयिष्यताम् आन्धयिष्यन् आन्धयिष्यः आन्धयिष्यतम् आन्धयिष्यत आन्धयिष्यम् आन्धयिष्याव आन्धयिष्याम आत्मनेपदपक्षे आन्धयिष्यत आन्धयिष्येताम् आन्धयिष्यन्त आन्धयिष्यथाः आन्धयिष्येथाम् आन्धयिष्यध्वम् आन्धयिष्ये आन्धयिष्यावहि आन्धयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः च अग्रे अस्य निजभावपक्षे अपि रूपाणि भवेयुः खलु, यतोहि अदन्तत्वस्य फलं तदेव, एवं खलु। अतः लटि अन्धति अन्धतः अन्धन्ति अन्धसि अन्धत्थः अन्धथ अन्धामि अन्धावः अन्धामः। लिटि अन्धाञ्चकार अन्धाञ्चक्रतुः अन्धाञ्चक्रुः अन्धाञ्चक्रथ अन्धाञ्चक्रतुः अन्धाञ्चक्र अन्धाञ्चकार अन्धाञ्चक्र अन्धाञ्चक्रुव अन्धाञ्चक्रुम। भुवि लिटि अन्धां बभूव अन्धां बभूवतुः अन्धां बभूवुः अन्धां बभूविथ अन्धां बभूवथुः अन्धां बभूव अन्धां बभूव अन्धां बभूविव अन्धां बभूविम। असि लिटि अन्धामास अन्धामासतुः अन्धामासुः अन्धामासिथ अन्धामासथुः अन्धामास अन्धामास अन्धामासिव अन्धामासिम। लुटि अन्धिता अन्धितारौ अन्धितारः अन्धितासि अन्धितास्थः अन्धितास्थ अन्धितास्मि अन्धितास्वः अन्धितास्मः। लृटि अन्धिष्यति अन्धिष्यतः अन्धिष्यन्ति अन्धिष्यसि अन्धिष्यथः अन्धिष्यथ अन्धिष्यामि अन्धिष्यावः अन्धिष्यामः। लोटि अन्धतु अन्धतात् अन्धताम् अन्धन्तु अन्ध अन्धतात् अन्धतम् अन्धत अन्धानि अन्धाव अन्धाम। लङि आन्धत् आन्धताम् आन्धन् आन्धः आन्धतम् आन्धत आन्धम् आन्धाव आन्धाम। ततः विधिलिङि अन्धेत् अन्धेताम् अन्धेयुः अन्धेः अन्धेतम् अन्धेत अन्धेयम् अन्धेव अन्धेम। आशीलिङि अन्ध्यात् अन्ध्यास्ताम् अन्ध्यासुः अन्ध्याः अन्ध्यास्तम् अन्ध्यास्त अन्ध्यासम् अन्ध्यास्व अन्ध्यास्म। लुङि आन्धीत् आन्धिष्टाम् आन्धिषुः आन्धीः आन्धिष्टम् आन्धिष्ट आन्धिषम् आन्धिष्व आन्धिष्म। लृङि आन्धिष्यत् आन्धिष्यताम् आन्धिष्यन् आन्धिष्यः आन्धिष्यतम् आन्धिष्यत आन्धिष्यम् आन्धिष्याव आन्धिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः अस्ति दण्ड दण्डनिपातने। दण्डनिपातनार्थे अयं धातुः भवति। अस्य
णिचि अलोपे च सति दण्डि इति धातुः सम्पद्यते लटि परस्मैपदपक्षे। दण्डयति दण्डयतः दण्डयन्ति दण्डयसि दण्डयत्थः दण्डयथ दण्डयामि दण्डयावः दण्डयामः आत्मनेपदपक्षे। दण्डयते दण्डयेते दण्डयन्ते दण्डयसे दण्डयेथे दण्डयद्भे दण्डये दण्डयावहे दण्डयामहे। ततः लिटि परस्मैपदपक्षे दण्डयाञ्चकार दण्डयाञ्चक्रतुः दण्डयाञ्चक्रुः दण्डयाञ्चकर्थ दण्डयाञ्चक्रतुः दण्डयाञ्चक्र दण्डयाञ्चकार दण्डयाञ्चकर दण्डयाञ्चकृव दण्डयाञ्चक्रम भूलिटि। दण्डयां बभूव दण्डयां बभूवतुः दण्डयां बभूवुः दण्डयां बभूविथ दण्डयां बभूवथुः दण्डयां बभूव दण्डयां बभूव दण्डयां बभूविव दण्डयां बभूविम। असिलिटि दण्डयामास दण्डयामासतुः दण्डयामासुः दण्डयामासिथ दण्डयामासथुः दण्डयामास दण्डयामास दण्डयामासिव दण्डयामासिम। आत्मनेपदपक्षे दण्डयाञ्चकार दण्डयाञ्चक्रतुः दण्डयाञ्चक्रुः दण्डयाञ्चकर्थ दण्डयाञ्चक्रतुः दण्डयाञ्चक्र दण्डयाञ्चकार दण्डयाञ्चकर दण्डयाञ्चकृव नैव दण्डयाञ्चक्रे दण्डयाञ्चक्राते दण्डयाञ्चक्रिरे दण्डयाञ्चकृषे दण्डयाञ्चक्राथे दण्डयाञ्चकृड्भे दण्डयाञ्चक्रे दण्डयाञ्चकृवहे दण्डयाञ्चकृमहे इति इमानि रूपाणि आत्मनेपदपक्षे लिटि भवन्ति। लुटि परस्मैपदपक्षे दण्डयिता दण्डयितारो दण्डयितारः दण्डयितासि दण्डयितास्थः दण्डयितास्था दण्डयितास्मि दण्डयितास्वः दण्डयितास्मः। आत्मनेपदपक्षे दण्डयिता दण्डयितारो दण्डयितारः दण्डयितासे दण्डयितासाथे दण्डयिताद्भे दण्डयिताहे दण्डयितास्वहे दण्डयितास्महे। लृटि परस्मैपदपक्षे दण्डयिष्यति दण्डयिष्यतः दण्डयिष्यन्ति दण्डयिष्यसि दण्डयिष्यथः दण्डयिष्यथ दण्डयिष्यामि दण्डयिष्यावः दण्डयिष्यामः। आत्मनेपदपक्षे दण्डयिष्यते दण्डयिष्येते दण्डयिष्यन्ते दण्डयिष्यसे दण्डयिष्येथे दण्डयिष्यद्भे दण्डयिष्ये दण्डयिष्यावहे दण्डयिष्यामहे। लोटि परस्मैपदपक्षे दण्डयतु दण्डयतात दण्डयतां दण्डयन्तु दण्डय दण्डयतात दण्डयतं दण्डयत दण्डयानि दण्डयाव दण्डयाम। आत्मनेपदपक्षे दण्डयतां दण्डयेतां दण्डयन्तां दण्डयस्व दण्डयेथां दण्डयध्वं दण्डयै दण्डयावहै दण्डयामहि। लङि परस्मैपदपक्षे अदण्डयत् अदण्डयताम् अदण्डयन् अदण्डयः अदण्डयतम् अदण्डयत अदण्डयम् अदण्डयाव अदण्डयामः। आत्मनेपदपक्षे अदण्डयता अदण्डयेताम् अदण्डयन्त अदण्डयथाः अदण्डयेथाम् अदण्डयध्वम् अदण्डये अदण्डयावहि अदण्डयामहि। ततः विधिः परस्मैपदपक्षे दण्डयेत दण्डयेतां दण्डयेयुः दण्डयेः दण्डयेतं दण्डयेत दण्डयेयं दण्डयेव दण्डयेम। आत्मनेपदपक्षे दण्डयेत दण्डयेयातां दण्डयेरन् दण्डयेथाः दण्डयेयाथां दण्डयेध्वं दण्डयेय दण्डयेवहि दण्डयेमहि। आशीलिङ्गि परस्मैपदपक्षे दण्ड्यात् दण्ड्यास्तां दण्ड्यासुः दण्ड्याः दण्ड्यास्तं दण्ड्यास्त दण्ड्यासं दण्ड्यास्व दण्ड्यास्म। आत्मनेपदपक्षे दण्डयिषीष्ट दण्डयिषीयास्तां दण्डयिषीरन् दण्डयिषीष्ठाः दण्डयिषीयास्थां दण्डयिषीध्वं दण्डयिषीय दण्डयिषीवहि दण्डयिषीमहि। लुङि परस्मैपदपक्षे अददण्डत् अददण्डताम् अददण्डन् अददण्डः अददण्डतम् अददण्डत अददण्डम् अददण्डाव अददण्डाम। आत्मनेपदपक्षे अददण्डता अददण्डेताम् अददण्डन्त अददण्डथाः अददण्डेथाम् अददण्डध्वम् अददण्डे अददण्डावहि अददण्डामहि। लृङि परस्मैपदपक्षे अदण्डयिष्यत् अदण्डयिष्यताम् अदण्डयिष्यन् अदण्डयिष्यः अदण्डयिष्यतम् अदण्डयिष्यत अदण्डयिष्यम् अदण्डयिष्याव अदण्डयिष्याम। ततः आत्मनेपदपक्षे अदण्डयिष्यत अदण्डयिष्येताम् अदण्डयिष्यन्तम् अदण्डयिष्यन्त अदण्डयिष्यथाः अदण्डयिष्येथाम् अदण्डयिष्यध्वम् अदण्डयिष्ये अदण्डयिष्यावहि अदण्डयिष्यामहि। ततः तत्र निजभावपक्षे दण्डति दण्डतः दण्डन्ति दण्डसि दण्डथः दण्डथ दण्डामि दण्डावः दण्डामः। लिटि दण्डाञ्चकार दण्डाञ्चक्रतुः दण्डाञ्चक्रुः दण्डाञ्चकर्थ दण्डाञ्चक्रतुः दण्डाञ्चक्र दण्डाञ्चकार दण्डाञ्चकर दण्डाञ्चकृव दण्डाञ्चक्रम भुविलिटि दण्डां बभूव दण्डां बभूवतुः दण्डां बभूवुः दण्डां बभूविथ दण्डां बभूवथुः दण्डां बभूव दण्डां बभूव दण्डां बभूविव दण्डां बभूविम। असिलिटि दण्डामास दण्डामासतुः दण्डामासुः दण्डामासिथ दण्डामासथुः दण्डामास दण्डामास दण्डामासिव दण्डामासिम।
लुटि दण्डिता दण्डितारौ दण्डितारः दण्डितासि दण्डितास्थः दण्डितास्थः दण्डितास्मि दण्डितास्वः दण्डितास्मः लृटि दण्डिष्यति दण्डिष्यतः दण्डिष्यन्ति दण्डिष्यसि दण्डिष्यत्थः दण्डिष्यथः दण्डिष्यामि दण्डिष्यावः दण्डिष्यामः लोटि दण्डतु दण्डतातु दण्डतां दण्डन्तु दण्डदण्डतातु दण्डतं दण्डत दण्डानि दण्डावदण्डामा लङि अदण्डत् अदण्डत् अदण्डताम् अदण्डन् अदण्डः अदण्डतम् अदण्डत अदण्डम् अदण्डाव अदण्डाम विधिः दण्डेत् दण्डेतां दण्डेयुः दण्डेः दण्डेतं दण्डेत दण्डेयं दण्डेव दण्डेम आशिलिङ्गि दण्ड्यात् दण्ड्यास्तां दण्ड्यासुः दण्ड्याः दण्ड्यास्तं दण्ड्यास्ता दण्ड्यासं दण्ड्यास्व दण्ड्यास्म लुङि अदण्डीत् अदण्डिष्टाम् अदण्डिषुः अदण्डीः अदण्डिष्टम् अदण्डिष्ट अदण्डिषम् अदण्डिष्व अदण्डिष्म अदण्डीः अदण्डिष्ट अदण्डिष्ट एवम् अग्रे लृङि अदण्डिष्यत् अदण्डिष्यताम् अदण्डिष्यन् अदण्डिष्यः अदण्डिष्यतम् अदण्डिष्यत अदण्डिष्यम् अदण्डिष्याव अदण्डिष्याम इति अस्य धातोः रूपाणि भवन्ति। अग्रे धातुः वर्तते अङ्कपदे लक्षणे च पदे अपि पदार्थः अपि लक्षणार्थोऽपि अयं धातुः भवति सकर्मक एव तत्र अङ्क एतस्मात् णिचि लघुपदगुणे च सति अङ्की इति धातुः सिद्धः भवति लटिपरस्मैपदपक्षे तत्र अङ्कयति इति रूपं भवति मूले तु तावत् लुङः रूपम् आञ्चकत् इति दत्तमस्ति। अस्तु रूपाणि वदामः अङ्कयति अङ्कयतः अङ्कयन्ति अङ्कयसि अङ्कयथः अङ्कयथ अङ्कयामि अङ्कयावः अङ्कयामः आत्मनेपदपक्षे अङ्कयते अङ्कयेते अङ्कयन्ते अङ्कयसे अङ्कयेथे अङ्कयध्वे अङ्कये अङ्कयावहे अङ्कयामहे लिटिपरस्मैपदपक्षे अङ्कयाञ्चकार अङ्कयाञ्चक्रतुः अङ्कयाञ्चक्रुः अङ्कयान् चकर्थ अङ्कयाञ्चक्रतुः अङ्कयाञ्चक्र अङ्कयाञ्चकार अङ्कयाञ्चक्र अङ्कयाञ्चकृव अङ्कयाञ्चकृम ततः भुविलिटि अङ्कयां बभूव अङ्कयां बभूवतुः अङ्कयां बभूवुः अङ्कयां बभूविथ अङ्कयां बभूवथुः अङ्कयां बभूव अङ्कयां बभूव अङ्कयां बभूविव अङ्कयां बभूविम असिलिटि अङ्कयामास अङ्कयामासतुः अङ्कयामासुः अङ्कयामासिथ अङ्कयामासथुः अङ्कयामास अङ्कयामास अङ्कयामासिव अङ्कयामासिम लिटि आत्मनेपदपक्षे अङ्कयाञ्चक्रे अङ्कयाञ्चक्राते अङ्कयाञ्चक्रिरे अङ्कयाञ्चकृषे अङ्कयाञ्चक्राथे अङ्कयाञ्चकृड्भे अङ्कयाञ्चक्रे अङ्कयाञ्चकृभे अङ्कयाञ्चकृमहे लुटिपरस्मैपदपक्षे अङ्कयिता अङ्कयितारौ अङ्कयितारः अङ्कयितासि अङ्कयितास्थः अङ्कयितास्थ अङ्कयितास्मि अङ्कयितास्वः अङ्कयितास्मः आत्मनेपदपक्षे अङ्कयिता अङ्कयितारौ अङ्कयितारः अङ्कयितासे अङ्कयितासाथे अङ्कयिताद्वे अङ्कयिताहे अङ्कयितास्वहे अङ्कयितास्महे लृटिपरस्मैपदपक्षे अङ्कयिष्यति अङ्कयिष्यतः अङ्कयिष्यन्ति अङ्कयिष्यसि अङ्कयिष्यथः अङ्कयिष्यथ अङ्कयिष्यामि अङ्कयिष्यावः अङ्कयिष्यामः आत्मनेपदपक्षे अङ्कयिष्यते अङ्कयिष्येते अङ्कयिष्यन्ते अङ्कयिष्यसे अङ्कयिष्येथे अङ्कयिष्यद्वे अङ्कयिष्ये अङ्कयिष्यावहे अङ्कयिष्यामहे लोटिपरस्मैपदपक्षे अङ्कयतु अङ्कयतात् अङ्कयताम् अङ्कयन्तु अङ्कय अङ्कयतात् अङ्कयतम् अङ्कयत अङ्कयानि अङ्कयाव अङ्कयाम आत्मनेपदपक्षे अङ्कयताम् अङ्कयेताम् अङ्कयन्ताम् अङ्कयस्व अङ्कयेथाम् अङ्कयध्वम् अङ्कयै अङ्कयावहै अङ्कयामहै लङि परस्मैपदपक्षे आडजादीनाम् आटश्चेति स्मर्तव्यम् अतः आङ्कयत् आङ्कयताम् आङ्कयन् आङ्कयः आङ्कयतम् आङ्कयत आङ्कयम् आङ्कयाव आङ्कयाम आत्मनेपदपक्षे आङ्कयत आङ्कयेताम् आङ्कयन्त आङ्कयथाः आङ्कयेथाम् आङ्कयध्वम् आङ्कये आङ्कयावहि आङ्कयामहि विधिः परस्मैपदपक्षे अङ्कयेत् अङ्कयेताम् अङ्कयेयुः अङ्कयेः अङ्कयेतम् अङ्कयेत अङ्कयेयम् अङ्कयेव अङ्कयेम आत्मनेपदपक्षे अङ्कयेत अङ्कयेयाताम् अङ्कयेरन् अङ्कयेथाः अङ्कयेयाथाम् अङ्कयेध्वम् अङ्कयेय अङ्कयेवहि अङ्कयेमहि आशीर्लिङ्गि परस्मैपदपक्षे अङ्क्यात् अङ्क्यास्ताम् अङ्क्यासुः अङ्क्याः अङ्क्यास्तम् अङ्क्यास्त अङ्क्यासम् अङ्क्यास्व अङ्क्यास्म आत्मनेपदपक्षे अङ्कयीषीष्ट अङ्कयीषीयास्ताम् अङ्कयीषीरन् अङ्कयीषीष्ठाः अङ्कयीषीयास्थाम् अङ्कयीषीढ्वम् अङ्कयीषीय अङ्कयीषीवहि अङ्कयीषीमहि ततः लुङि परस्मैपदपक्षे आञ्चकत्
आञ्चकताम् आञ्चकन् आञ्चकः आञ्चकतम् आञ्चकत आञ्चकम् आञ्चकाव आञ्चकाम आत्मनेपदपक्षे आञ्चकत आञ्चकेताम् आञ्चकन्त आञ्चकथाः आञ्चकेथाम् आञ्चकद्धम् आञ्चके आञ्चकावहि आञ्चकामहि। ततः लृङि परस्मैपदपक्षे आङ्कयिष्यत् आङ्कयिष्यताम् आङ्कयिष्यन् आङ्कयिष्यः आङ्कयिष्यतम् आङ्कयिष्यत आङ्कयिष्यम् आङ्कयिष्याव आङ्कयिष्याम। ततः आत्मनेपदपक्षे आङ्कयिष्यत आङ्कयिष्येताम् आङ्कयिष्यन्त आङ्कयिष्यथाः आङ्कयिष्येथाम् आङ्कयिष्यध्वम् आङ्कयिष्ये आङ्कयिष्यावहि आङ्कयिष्यामहि इति इमानि अत्र रूपाणि सन्ति। अग्रे धातुः भवति अङ्ग इति। अङ्ग च आञ्जगत् इति लुङः एकं रूपं दत्तम् अस्ति, परन्तु अङ्क इति धातोः निजभावपक्षे अपि रूपाणि सम्भवन्ति खलु, अतः तानि आदौ वदामः। लटि अङ्कति अङ्कतः अङ्कन्ति अङ्कसि अङ्कथः अङ्कथः अङ्कामि अङ्कावः अङ्कामः। लिटि अङ्काञ्चकार अङ्काञ्चक्रतुः अङ्काञ्चक्रुः अङ्काञ्चकर्थ अङ्काञ्चक्रतुः अङ्काञ्चक्र अङ्काञ्चकार अङ्काञ्चक्र अङ्काञ्चकृव अङ्काञ्चकृम। भुलिटि अङ्कां बभूव अङ्कां बभूवतुः अङ्कां बभूवुः अङ्कां बभूविध अङ्कां बभूवथुः अङ्कां बभूव अङ्कां बभूव अङ्कां बभूविव अङ्कां बभूविम। असिरिटि अङ्कामास अङ्कामासतुः अङ्कामासुः अङ्कामासिथ अङ्कामासथुः अङ्कामास अङ्कामास अङ्कामासिव अङ्कामासिम। ततः लुटि अंकिता अंकितारौ अंकितारः अंकितासि अंकितास्थः अंकितास्थ अंकितास्मि अंकितास्वः अंकितास्मः। लृटि अंकिष्यति अंकिष्यतः अंकिष्यन्ति अंकिष्यसि अंकिष्यथः अंकिष्यथ अंकिष्यामि अंकिष्यावः अंकिष्यामः। लोटि अंकतु अंकतात् अंकताम् अंकन्तु अंक अंकतात् अंकतम् अंकत अंकानि अंकाव अंकाम। लुङि आङ्कत् आङ्कताम् आङ्कन् आङ्कः आङ्कतम् आङ्कत आङ्कम् आङ्काव आङ्काम। विधिङि अङ्केत अङ्केताम् अङ्केयुः अङ्केः अङ्केतम् अङ्केत अङ्केयम् अङ्केव अङ्केम। आशिलिङि अङ्क्यात् अङ्क्यास्ताम् अङ्क्यासुः अङ्क्याः अङ्क्यास्तम् अङ्क्यास्त अङ्क्यासम् अङ्क्यास्व अङ्क्यास्म। लुङि आङ्कीत आङ्किष्टाम् आङ्किषुः आङ्कीः आङ्किष्टम् आङ्किष्टा आङ्किषम् आङ्किष्व आङ्किष्म। लृङि आङ्किष्यत् आङ्किष्यताम् आङ्किष्यन् आङ्किष्यः आङ्किष्यतम् आङ्किष्यत आङ्किष्यम् आङ्किष्याव आङ्किष्याम इति एतद्धातोः रूपाणि भवन्ति। ततः अग्रे अङ्ग इति धातुः अपि तदेव पदे लक्षणार्थे च भवति, अतः तस्य रूपाणि वयं वदामः। अत्र णिचि अलोपे च सति अङ्गि इति धातुः सिद्धः भवति, अतः लटि परस्मैपदपक्षे अङ्गयति अङ्गयतः अङ्गयन्ति अङ्गयसि अङ्गयथः अङ्गयथ अङ्गयामि अङ्गयावः अङ्गयामः। आत्मनेपदपक्षे अङ्गयते अङ्गयेते अङ्गयन्ते अङ्गयसे अङ्गयेथे अङ्गयध्वे अङ्गये अङ्गयावहे अङ्गयामहे। ततः लिटि परस्मैपदपक्षे अङ्गयाञ्चकार अङ्गयाञ्चक्रतुः अङ्गयाञ्चक्रुः अङ्गयाञ्चकर्थ अङ्गयाञ्चक्रतुः अङ्गयाञ्चक्र अङ्गयाञ्चकार अङ्गयाञ्चकर अङ्गयाञ्चकृव अङ्गयाञ्चकृम। भूलिटि अङ्गयां बभूव अङ्गयां बभूवतुः अङ्गयां बभूवुः अङ्गयां बभूविध अङ्गयां बभूवथुः अङ्गयां बभूव अङ्गयां बभूव अङ्गयां बभूविव अङ्गयां बभूविम। असिलिटि अङ्गयामास अङ्गयामासतुः अङ्गयामासुः अङ्गयामासिथ अङ्गयामासथुः अङ्गयामास अङ्गयामास अङ्गयामासिव अङ्गयामासिम। ततः आत्मनेपदपक्षे अङ्गयाञ्चक्रे अङ्गयाञ्चक्राते अङ्गयाञ्चक्रिरे अङ्गयाञ्चकृषे अङ्गयाञ्चक्राथे अङ्गयाञ्चकृड्वे अङ्गयाञ्चक्रे अङ्गयाञ्चकृवहे अङ्गयाञ्चकृमहे। लुटि परस्मैपदपक्षे अङ्गयिता अङ्गयितारौ अङ्गयितारः अङ्गयितासि अङ्गयितास्थः अङ्गयितास्थ अङ्गयितास्मि अङ्गयितास्वः अङ्गयितास्मः। आत्मनेपदपक्षे अङ्गयिता अङ्गयितारौ अङ्गयितारः अङ्गयितासे अङ्गयितासाथे अङ्गयिताद्वहे अङ्गयिताहे अङ्गयितास्वहे अङ्गयितास्महे। लृटि परस्मैपदपक्षे अङ्गयिष्यति अङ्गयिष्यतः अङ्गयिष्यन्ति अङ्गयिष्यसि अङ्गयिष्यथः अङ्गयिष्यथ अङ्गयिष्यामि अङ्गयिष्यावः अङ्गयिष्यामः। आत्मनेपदपक्षे अङ्गयिष्यते अङ्गयिष्येते अङ्गयिष्यन्ते अङ्गयिष्यसे अङ्गयिष्येथे अङ्गयिष्यद्वे अङ्गयिष्ये अङ्गयिष्यावहे अङ्गयिष्यामहे। लोटि परस्मैपदपक्षे अङ्गयतु अङ्गयतात् अङ्गयताम् अङ्गयन्तु अङ्गय अङ्गयतात् अङ्गयतम् अङ्गयत अङ्गयानि अङ्गयाव अङ्गयाम। आत्मनेपदपक्षे अङ्गयताम् अङ्गयेताम् अङ्गयन्ताम् अङ्गयस्व अङ्गयेथाम् अङ्गयध्वम् अङ्गयै अङ्गयावहै अङ्गयामहै।
विधि नैव लङि परस्मैपदपक्षे आङ्गयत् आङ्गयताम् आङ्गयन् आङ्गयः आङ्गयतम् आङ्गयत आङ्गयम् आङ्गयाव आङ्गयाम आत्मनेपदपक्षे आङ्गयत आङ्गयेताम् आङ्गयन्त आङ्गयथाः आङ्गयेथाम् आङ्गयध्वम् आङ्गये आङ्गयावहे वहि आङ्गयामहि विधिलिङ्गे परस्मैपदे पदे अङ्गयेत् अङ्गयेताम् अङ्गयेयुः अङ्गयेः अङ्गयेतम् अङ्गयेत अङ्गयेयम् अङ्गयेव अङ्गयेम आत्मनेपदपक्षे अङ्गयेत अङ्गयेयाताम् अङ्गयेरन् अङ्गयेथाः अङ्गयेयाथाम् अङ्गयेध्वम् अङ्गयेय अङ्गयेवहि अङ्गयेमहि आशीलिङ्गे परस्मैपदपक्षे अङ्ग्यात् अङ्ग्यास्ताम् अङ्ग्यासुः अङ्ग्याः अङ्ग्यास्तम् अङ्ग्यास्त अङ्ग्यासम् अङ्ग्यास्व अङ्ग्यास्म आत्मनेपदपक्षे अङ्गयीषीष्ट अङ्गयीषीयास्ताम् अङ्गयीषीरन् अङ्गयीषीष्ठाः अङ्गयीषीयास्थाम् अङ्गयीषीध्वम् अङ्गयीषीय अङ्गयीषीवहि अङ्गयीषीमहि ततः लुङि परस्मैपदपक्षे आञ्जगत् आञ्जगताम् आञ्जगन् आञ्जगः आञ्जगतम् आञ्जगत आञ्जगम् आञ्जगाव आञ्जगाम आत्मनेपदपक्षे आञ्जगत आञ्जगेताम् आञ्जगन्त आञ्जगेथाः आञ्जगेथाम् आञ्जगध्वम् आञ्जगे आञ्जगावहि आञ्जगामहि ततः लृङि परस्मैपदपक्षे आङ्गयिष्यत् आङ्गयिष्यताम् आङ्गयिष्यन् आङ्गयिष्यः आङ्गयिष्यतम् आङ्गयिष्यत आङ्गयिष्यम् आङ्गयिष्याव आङ्गयिष्याम आत्मनेपदपक्षे आङ्गयिष्यत आङ्गयिष्येताम् आङ्गयिष्यन्त आङ्गयिष्यथाः आङ्गयिष्येथाम् आङ्गयिष्यध्वम् आङ्गयिष्ये आङ्गयिष्यावहि आङ्गयिष्यामहि ततः अग्रे धातुद्वयम् अस्ति अनैव अङ्ग इत्येतस्य निजभावपक्षे अपि रूपाणि वदामः खलु अतः लटि अङ्गति अङ्गतः अङ्गन्ति अङ्गसि अङ्गथः अङ्गथः अङ्गामि अङ्गावः अङ्गामः लिटि अङ्गाञ्चकार अङ्गाञ्चक्रुतुः अङ्गाञ्चक्रुः अङ्गाञ्चकर्थ अङ्गाञ्चक्रुतुः अङ्गाञ्चक्र अङ्गाञ्चकार अङ्गाञ्चकर अङ्गाञ्चकृव अङ्गाञ्चकृम भुविलिटि अङ्गाम्बभूव अङ्गाम्बभूवतुः अङ्गाम्बभूवुः अङ्गाम्बभूविध अङ्गाम्बभूवथुः अङ्गाम्बभूव अङ्गाम्बभूव अङ्गाम्बभूविव अङ्गाम्बभूविम असिलिटि अङ्गामास अङ्गामासतुः अङ्गामासुः अङ्गामासितः अङ्गामासतुः अङ्गामास अङ्गामास अङ्गामासिव अङ्गामासिम लुटि अङ्किता अङ्कितारौ अङ्कितारः अङ्कितासि अङ्कितास्थः अङ्कितास्थ अङ्कितास्मि अङ्कितास्वः अङ्कितास्मः लृटि अङ्गिष्यति अङ्गिष्यतः अङ्गिष्यन्ति अङ्गिष्यसि अङ्गिष्यथः अङ्गिष्यथः अङ्गिष्यामि अङ्गिष्यावः अङ्गिष्यामः लोटि अङ्गतु अङ्गतात् अङ्गताम् अङ्गन्तु अङ्गतात् अङ्गतम् अङ्गत अङ्गानि अङ्गाव अङ्गाम लङि आङ्गत् आङ्गताम् आङ्गन् आङ्गः आङ्गतम् आङ्गत आङ्गम् आङ्गाव आङ्गाम विधिलिङि अङ्गेत अङ्गेताम् अङ्गेयुः अङ्गेः अङ्गेतम् अङ्गेत अङ्गेयम् अङ्गेव अङ्गेम आशीलिङि अङ्ग्यात् अङ्ग्यास्ताम् अङ्ग्यासुः अङ्ग्याः अङ्ग्यास्तम् अङ्ग्यास्त अङ्ग्यासम् अङ्ग्यास्व अङ्ग्यास्म लुङि आङ्गीत आङ्गिष्टाम् आङ्गिषुः आङ्गीः आङ्गिष्टम् आङ्गिष्ट आङ्गिषम् आङ्गिष्व आङ्गिष्म लृङि आङ्गिष्यत् आङ्गिष्यताम् आङ्गिष्यन् आङ्गिष्यः आङ्गिष्यतम् आङ्गिष्यत आङ्गिष्यम् आङ्गिष्याव आङ्गिष्याम इति इमानि अत्र रूपाणि भवन्ति अग्रे सुख दुःख तत्क्रियायाम् इति धातुद्वयं दृश्यते अर्थात् सुखक्रिया दुःखक्रिया च या वर्तते तादृशे अर्थे एषा एतद्धातुद्वयं भवति व्याख्याता कथयति तत्क्रियायां कथयति सुखानुकूले दुःखानुकूले च व्यापारे इत्यर्थः सुखदुःखेति प्रातिपदिकाभ्यां तत्करोति इत्यर्थे णिच् स्यादिति यावत् एवम् एषः कथयन्नस्ति प्रातिपदिकात् धात्वर्थेत्येव आभ्यां णिजित्याहुः इति केचन कथयन्ति परन्तु धातुपाठे तु पृथक्तया धातुत्वेनापि अत्र पाठः दृश्यमानः वर्तते एवं खलु अतः इति उच्यते अस्य अनयोः धात्वोः रूपाणि वदामः सुख इति धातोः णिचि अलोपे च सति सुखी इति धातुः सम्पद्यते ण्यन्तः अस्य लटि परस्मैपदपक्षे सुखयति सुखयतः सुखयन्ति सुखयसि सुखयथः सुखयथ सुखयामि सुखयावः सुखयामः आत्मनेपदपक्षे सुखयते सुखयेते सुखयन्ते सुखयसे सुखयेथे सुखयध्वे सुखये सुखयावहे सुखयामहे लिटि परस्मैपदपक्षे
सुखयाञ्चकार सुखयाञ्चक्रतुः सुखयाञ्चक्रुः सुखयाञ्चकर्थ सुखयाञ्चक्रतुः सुखयाञ्चक्र सुखयाञ्चकार सुखयाञ्चकर सुखयान् चक्रुव सुखयाञ्चक्रुम भुविलिटि सुखयां बभूव सुखयां बभूवतुः सुखयां बभूवुः सुखयां बभूविथ सुखयां बभूवथुः सुखयां बभूव सुखयां बभूव सुखयां बभूविव सुखयां बभूविम असिलिटि सुखयामास सुखयामासतुः सुखयामासुः सुखयामासिथ सुखयामासतुः सुखयामास सुखयामास सुखयामासिव सुखयामासिम आत्मनेपदपक्षे सुखयाञ्चक्रे सुखयाञ्चक्राते सुखयाञ्चक्रिरे सुखयाञ्चकृषे सुखयाञ्चक्राथे सुखयाञ्चकृढ्वे सुखयाञ्चक्रे सुखयाञ्चकृवहे सुखयाञ्चकृमहे लूटि परस्मै पदपक्षे सुखयिता सुखयितारो सुखयितारः सुखयितासि सुखयितास्थः सुखयितास्थ सुखयितास्मि सुखयितास्वः सुखयितास्मः ततः आत्मनेपदपक्षे सुखयितासे सुखयितासाथे सुखयिताद्भे सुखयिताहे सुखयितास्वहे सुखयितास्महे सुखयिता है नैव लृटि परस्मैपदपक्षे सुखयिष्यति सुखयिष्यतः सुखयिष्यन्ति सुखयिष्यसि सुखयिष्यथः सुखयिष्यथ सुखयिष्यामि सुखयिष्यावः सुखयिष्यामः आत्मनेपदपक्षे सुखयिष्यते सुखयिष्येते सुखयिष्यन्ते सुखयिष्यसे सुखयिष्येथे सुखयिष्यद्वे सुखयिष्ये सुखयिष्यावहे सुखयिष्यामहे लोटि परस्मैपदपक्षे सुखयतु सुखयतात् सुखयतां सुखयन्तु सुखय सुखयतात् सुखयतं सुखयत सुखयानि सुखयाव सुखयाम आत्मनेपदपक्षे सुखयतां सुखयेतां सुखयन्तां सुखयस्व सुखयेथां सुखयध्वं सुखयै सुखयावहै सुखयामहै लङि परस्मैपदपक्षे असुखयत् असुखयताम् असुखयन् असुखयः असुखयतम् असुखयत असुखयम् असुखयाव असुखयाम आत्मनेपदपक्षे असुखयत असुखयेताम् असुखयन्त असुखयथाः असुखयेथाम् असुखयध्वम् असुखये असुखयावहि असुखयामहि ततः विधिनी परस्मैपदपक्षे सुखयेत् सुखयेतां सुखयेयुः सुखयेः सुखयेतं सुखयेत सुखयेयं सुखयेव सुखयेम आत्मनेपदपक्षे सुखयेत सुखयेयातां सुखयेयुः सुखयेत सुखयेयातां सुखयेरन् सुखयेथाः सुखयेयाथां सुखयेध्वं सुखयेय सुखयेवहि सुखयेमहि ततः आशीलिङ्गे परस्मैपदपक्षे सुख्यात् सुख्यास्तां सुख्यासुः सुख्याः सुख्यास्तं सुख्यास्त सुख्यासं सुख्यास्व सुख्यास्म आत्मनेपदपक्षे सुखयिषीष्ट सुखयिषीयास्तां सुखयिषीरन् सुखयिषीष्ठाः सुखयिषीयास्थां सुखयिषीढ्वं सुखयिषीय सुखयिषीवहि सुखयिषीमहि ततः लुङि परस्मैपदपक्षे असुसुखत् असुसुखताम् असुसुखन् असुसुखः असुसुखतम् असुसुखत असुसुखम् असुसुखाव असुसुखाम आत्मनेपदपक्षे असुसुखता असुसुखेताम् असुसुखन्त असुसुखथाः असुसुखेथाम् असुसुखध्वम् असुसुखे असुसुखावहि असुसुखामहि ततः लृङि परस्मैपदपक्षे असुखयिष्यत् असुखयिष्यताम् असुखयिष्यन् असुखयिष्यः असुखयिष्यतम् असुखयिष्यत असुखयिष्यम् असुखयिष्याव असुखयिष्याम आत्मनेपदपक्षे असुखयिष्यत असुखयिष्येताम् असुखयिष्यन्त असुखयिष्यथाः असुखयिष्येथाम् असुखयिष्यध्वम् असुखयिष्ये असुखयिष्यावहि असुखयिष्यामहि अग्रे दुःख इति धातुः भवति अस्य णिचि अलोपे च सति दुःखी इति धातुः भवति अतः अस्य रूपाणि वयं कथयामः अधुना लटि परस्मैपदपक्षे दुःखयति दुःखयतः दुःखयन्ति दुःखयसि दुःखयतः दुःखयथ दुःखयामि दुःखयावः दुःखयामः आत्मनेपदपक्षे दुःखयते दुःखयेते दुःखयन्ते दुःखयसे दुःखयेथे दुःखयध्वे दुःखये दुःखयावहे दुःखयामहे ततः लिटि परस्मैपदपक्षे दुःखयाञ्चकार दुःखयाञ्चक्रतुः दुःखयाञ्चक्रुः दुःखयाञ्चकर्थ दुःखयाञ्चक्रतुः दुःखयाञ्चक्र दुःखयाञ्चक्र दुःखयाञ्चक्रुव दुःखयाञ्चकार दुःखयाञ्चक्र दुःखयाञ्चक्रुव दुःखयाञ्चक्रुम ततः भुविलिटि दुःखयां बभूव दुःखयां बभूवतुः दुःखयां बभूवुः दुःखयां बभूविथ दुःखयां बभूवथुः दुःखयां बभूव दुःखयां बभूव दुःखयां बभूविव दुःखयां बभूविम असिलिटि
दुःखयामास दुःखयामासतुः दुःखयामासुः दुःखयामासितः दुःखयामासथुः दुःखयामास दुःखयामास दुःखयामासिव दुःखयामासिम। ततः आत्मनेपदपक्षे दुःखयाञ्चक्रे दुःखयाञ्चक्राते दुःखयाञ्चक्रिरे दुःखयाञ्चकृषे दुःखयाञ्चक्राथे दुःखयाञ्चकृड्ढे दुःखयाञ्चक्रे दुःखयाञ्चकृवहे दुःखयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे दुःखयिता दुःखयितारौ दुःखयितारः दुःखयितासि दुःखयितास्तः दुःखयितास्तः दुःखयितास्मि दुःखयितास्वः दुःखयितास्म तास्मः। आत्मनेपदपक्षे दुःखयिता दुःखयितारौ दुःखयितारः दुःखयितासे दुःखयितासाते दुःखयिताथे दुःखयिताहे दुःखयितास्वहे दुःखयितास्महे। लृटि परस्मैपदपक्षे दुःखयिष्यति दुःखयिष्यतः दुःखयिष्यन्ति दुःखयिष्यसि दुःखयिष्यथः दुःखयिष्यथः दुःखयिष्यामि दुःखयिष्यावः दुःखयिष्यामः। आत्मनेपदपक्षे दुःखयिष्यते दुःखयिष्येते दुःखयिष्यन्ते दुःखयिष्यसे दुःखयिष्येथे दुःखयिष्यध्वे दुःखयिष्ये दुःखयिष्यावहे दुःखयिष्यामहे। ततः लोटि परस्मैपदपक्षे दुःखयतु दुःखयतात् दुःखयतां दुःखयन्तु दुःखय दुःखयतात् दुःखयतं दुःखयथ दुःखयानि दुःखयाव दुःखयाम। आत्मनेपदपक्षे दुःखयतां दुःखयेतां दुःखयन्तां दुःखयस्व दुःखयेथां दुःखयध्वं दुःखयै दुःखयावहै दुःखयामहि। ततः लुङि परस्मैपदपक्षे अदुःखयत् क्षन्तव्य लङि परस्मैपदपक्षे अदुःखयत् अदुःखयताम् अदुःखयन् अदुःखयः अदुःखयतम् अदुःखयत अदुःखयम् अदुःखयाव अदुःखयाम। आत्मनेपदपक्षे अदुःखयत अदुःखयेताम् अदुःखयन्त अदुःखयथाः अदुःखयेथाम् अदुःखयध्वम् अदुःखये अदुःखयावहि अदुःखयामहि। ततः विधिलिङि परस्मैपदपक्षे दुःखये दुःखयेतां दुःखयेयुः दुःखयेः दुःखयेतं दुःखयेत दुःखयेयं दुःखयेव दुःखयेम। आत्मनेपदपक्षे दुःखयेत दुःखयेयातां दुःखयेरन् दुःखयेथाः दुःखयेयाथां दुःखयेध्वं दुःखयेय दुःखयेवहि दुःखयेमहि। आशीलिङि परस्मैपदपक्षे दुःख्यात् दुःख्यास्तां दुःख्यासुः दुःख्याः दुःख्यास्तं दुःख्यास्त दुःख्यासं दुःख्यास्व दुःख्यास्म। आत्मनेपदपक्षे दुःखयीशिष्ट दुःखयीषीयास्तां दुःखयीषीरन् दुःखयीशिष्ठाः दुःखयीषीयास्तां दुःखयीषीढ्वं दुःखयीषीय दुःखयीषीवहि दुःखयीषीमहि। तथा लुङि परस्मैपदपक्षे अदुदुःखत् अदुदुःखताम् अदुदुःखन् अदुदुःखः अदुदुःखतम् अदुदुःखत अदुदुःखम् अदुदुःखाव अदुदुःखाम। आत्मनेपदपक्षे अदुदुःखत अदुदुःखेथाम् अदुदुःखन्त अदुदुःखथाः अदुदुःखेथाम् अदुदुःखध्वम् अदुदुःखे अदुदुःखावहि अदुदुःखामहि। तथा लृङि परस्मैपदपक्षे अदुःखयिष्यत् अदुःखयिष्यताम् अदुःखयिष्यन् अदुःखयिष्यः अदुःखयिष्यतम् अदुःखयिष्यत अदुःखयिष्यम् अदुःखयिष्याव अदुःखयिष्याम। आत्मनेपदपक्षे अदुःखयिष्यत अदुःखयिष्येताम् अदुःखयिष्यन्त अदुःखयिष्यथाः अदुःखयिष्येथाम् अदुःखयिष्यध्वम् अदुःखयिष्ये अदुःखयिष्यावहि अदुःखयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे अग्रिमः धातुः भवति रस आस्वादनस्नेहयोः रस आस्वादनस्नेहनयोः इति एवं खलु। अस्य रूपाणि अधुना वदामः। तत्र णिचि परस्मैपदपक्षे न णिचि अदन्त अलोपे च सति रसि इति धातुः भवति। तत्र रसि इत्येतस्य धातोः लटि परस्मैपदपक्षे रसयति रसयतः रसयन्ति रसयसि रसयथः रसयथ रसयामि रसयावः रसयामः सकर्मक एव अयं धातुः भवति। ततः आत्मनेपदपक्षे
रसयते रसयेते रसयन्ते रसयसे रसयेथे रसयध्वे रसये रसयावहे रसयामहे। ततः लिटि परस्मैपदपक्षे रसयाञ्चकार रसयाञ्चक्रतुः रसयाञ्चक्रुः रसयाञ्चकर्थ रसयाञ्चक्रतुः रसयाञ्चक्र रसयाञ्चकार रसयाञ्चक्र रसयाञ्चकृव रसयाञ्चकृम। भुवि लिटि रसयां बभूव रसयां बभूवतुः रसयां बभूवुः रसयां बभूविथ रसयां बभूवथुः रसयां बभूव रसयां बभूव रसयां बभूविव रसयां बभूविम। ततः असि लिटि रसयामास रसयामासतुः रसयामासुः रसयामासिथ रसयामासथुः रसयामास रसयामास रसयामासिव रसयामासिम। आत्मनेपदपक्षे रसयाञ्चक्रे रसयाञ्चक्राते रसयाञ्चक्रिरे रसयाञ्चकृषे रसयाञ्चक्राथे रसयाञ्चकृढ्वे रसयाञ्चक्रे रसयाञ्चकृवहे रसयाञ्चकृमहे। ततः ततः लुटि परस्मैपदपक्षे लुटि परस्मैपदपक्षे रसयिता रसयितारौ रसयितारः रसयितासि रसयितास्थः रसयितास्थः रसयितास्मे रसयितास्वः रसयितास्मः। आत्मनेपदपक्षे रसयिता रसयितारौ रसयितारः रसयितासे रसयितासाथे रसयिताध्वे रसयिताहे रसयितास्वहे रसयितास्महे। लृटि परस्मैपदपक्षे रसयिष्यति रसयिष्यतः रसयिष्यन्ति रसयिष्यसि रसयिष्यथः रसयिष्यथ रसयिष्यामि रसयिष्यावः रसयिष्यामः। आत्मनेपदपक्षे रसयिष्यते रसयिष्येते रसयिष्यन्ते रसयिष्यसे रसयिष्येथे रसयिष्यध्वे रसयिष्ये रसयिष्यावहे रसयिष्यामहे। लोटि परस्मैपदपक्षे रसयतु रसयतात रसयतां रसयन्तु रसय रसयतात रसयतं रसयत रसयाणि नैव रसयानि रसयाव रसयाम। आत्मनेपदपक्षे रसयतां रसयेतां रसयन्तां रसयस्व रसयेथां रसयध्वं रसयै रसयावहै रसयामहे। लङि परस्मैपदपक्षे अरसयत् अरसयताम् अरसयन् अरसयः अरसयतम् अरसयत अरसयम् अरसयाव अरसयाम। आत्मनेपदपक्षे अरसयत अरसयेताम् अरसयन्त अरसयथाः अरसयेथाम् अरसयध्वम् अरसये अरसयावहि अरसयामहि। विधिलिङि परस्मैपदपक्षे रसयेत् रसयेतां रसयेयुः रसयेः रसयेतं रसयेत रसयेयं रसयेव रसयेम। आत्मनेपदपक्षे रसयेत रसयेयातां रसयेरन् रसयेथाः रसयेयाथां रसयेध्वं रसयेय रसयेवहि रसयेमहि। आशिलिङि परस्मैपदपक्षे रस्यात् रस्यास्तां रस्यासुः रस्याः रस्यास्तं रस्यास्त रस्यासं रस्यास्व रस्यास्म। आत्मनेपदपक्षे रसयिषीष्ट रसयिषीयास्तां रसयिषीरन् रसयिषीष्ठाः रसयिषीष्ठाः रसयिषीयास्तां रसयिषीढ्वं रसयिषीय रसयिषीवहि रसयिषीमहि। ततः अग्रे लुङि परस्मैपदपक्षे अररसत् अररसताम् अररसन् अररसः अररसतम् अररसत अररसम् अररसाव अररसाम। आत्मनेपदपक्षे अररसत अररसत अररसेताम् अररसन्त अररसथाः अररसेथाम् अररसध्वम् अररसे अररसावहि अररसामहि। ततः लृङि परस्मैपदपक्षे अरसयिष्यत् अरसयिष्यताम् अरसयिष्यन् अरसयिष्यः अरसयिष्यतम् अरसयिष्यत अरसयिष्यम् अरसयिष्याव अरसयिष्याम। आत्मनेपदपक्षे अरसयिष्यत अरसयिष्येताम् अरसयिष्यन्त अरसयिष्यथाः अरसयिष्येथाम् अरसयिष्यध्वम् अरसयिष्ये अरसयिष्यावहि अरसयिष्यामहि। अग्रे धातुः भवति व्यय वित्तसमुत्सर्गे एवं खलु नाम वित्तस्य समुत्सर्गे नाम तद् व्ययकरणे अयं धातुः भवति। तत्र मूले लुङः एकं रूपं दत्तमस्ति अवव्ययत् इति लुङि परस्मैपदपक्षे इदं रूपं दत्तं वर्तते। वयं क्रमशः सर्वाणि रूपाणि वदामः। अत्र णिचि अलोपे च सति व्ययि इति धातुः सिद्धः भवति। तत्र लटि परस्मैपदपक्षे व्यययति व्यययतः व्ययन्ति यकारत्रयं
त्रयोपेतं रूपं भविष्यति। व्यययसि, व्यययथः, व्यययथ, व्यययामि, व्यययावः, व्यययामः। आत्मनेपदपक्षे व्यययते, व्यययेते, व्यययन्ते, व्यययसे, व्यययेथे, व्यययध्वे, व्ययये, व्यययावहे, व्यययामहे। लिटि परस्मैपदपक्षे व्यययाञ्चकार, व्यययाञ्चक्रतुः, व्यययाञ्चक्रुः, व्यययाञ्चकर्थ, व्यययाञ्चक्रतुः, व्यययाञ्चक्र, व्यययाञ्चकार, व्यययाञ्चकर, व्यययाञ्चकृव, व्यययाञ्चकृम। ततः भुविलिटि व्यययां बभूव, व्यययां बभूवतुः, व्यययां बभूवुः, व्यययां बभूविथ, व्यययां बभूवथु, व्यययां बभूव, व्यययां बभूव, व्यययां बभूविव, व्यययां बभूविम। असिलिटि व्यययामास, व्यययामासतुः, व्यययामासुः, व्यययामासिथ, व्यययामासथुः, व्यययामास, व्यययामास, व्यययामासिव, व्यययामासिम। आत्मनेपदपक्षे व्यययाञ्चक्रे, व्यययाञ्चक्राते, व्यययाञ्चक्रिरे, व्यययाञ्चकृषे, व्यययाञ्चक्राथे, व्यययाञ्चकृड्वे, व्यययाञ्चक्रे, व्यययाञ्चकृवहे, व्यययाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे व्ययितासि, व्ययितास्थः नैव, व्ययिता, व्ययितारौ, व्ययितारः, व्ययितासि, व्ययितास्थः, व्ययितास्थ, व्ययितास्मि, व्ययितास्वः, व्ययितास्मः। आत्मनेपदपक्षे व्ययिता, व्ययितारौ, व्ययितारः, व्ययितासे, व्ययितासाथे, व्ययिताध्वे, व्ययिताहे, व्ययितास्वहे, व्ययितास्महे। ततः लृटि परस्मैपदपक्षे व्यययिष्यति, व्यययिष्यतः, व्यययिष्यन्ति, व्यययिष्यसि, व्यययिष्यथः, व्यययिष्यथ, व्यययिष्यामि, व्यययिष्यावः, व्यययिष्यामः। आत्मनेपदपक्षे व्यययिष्यते, व्यययिष्येते, व्यययिष्यन्ते, व्यययिष्यसे, व्यययिष्येथे, व्यययिष्यध्वे, व्यययिष्ये, व्यययिष्यावहे, व्यययिष्यामहे। लोटि परस्मैपदपक्षे व्यययतु, व्यययतात्, व्यययतां, व्यययन्तु, व्ययय, व्यययतात्, व्यययतं, व्ययत, व्यययानि, व्यययाव, व्यययामः। आत्मनेपदपक्षे व्यययतां, व्यययेतां, व्यययन्तां, व्यययस्व, व्यययथां, व्ययध्वं, व्यययै, व्यययावहै, व्यययामहै। ततः लङि परस्मैपदपक्षे अव्यययत्, अव्ययताम्, अव्यययन्त नैव, अव्यययन्, अव्यययः, अव्ययतम्, अव्ययतम्, अव्यययत, अव्यययम्, अव्यययाव, अव्यययाम। आत्मनेपदपक्षे अव्यययत, अव्यययेताम्, अव्यययन्त, अव्यययथाः, अव्यययेथाम्, अव्ययध्वम्, अव्ययये, अव्ययावहि, अव्यययावहि, अव्ययामहि। ततः विधिलिङ्गि परस्मैपदपक्षे व्यययेत्, व्यययेतां, व्यययेयुः, व्यययेः, व्यययेतं, व्यययेत, व्यययेयं, व्यययेव, व्यययेम। आत्मनेपदपक्षे व्यययेत, व्यययेयातां, व्यययेरन्, व्यययेथाः, व्यययेयाथां, व्यययेध्वं, व्यययेय, व्यययेवहि, व्यययेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे व्यय्यात्, व्यय्यास्तां, व्यय्यासुः, व्यय्याः, व्यय्यास्तं, व्यय्यास्त, व्यय्यासं, व्यय्यास्व, व्यय्यास्म। आत्मनेपदपक्षे व्यययीषीष्ट, व्ययीषीयास्तां, व्ययीषीरन्, व्ययीषीष्ठाः, व्ययीषीयास्थां, व्ययीषीध्वं, व्ययीषीय, व्ययीषीवहि, व्ययीषीमहि। ततः लुङि परस्मैपदपक्षे मूले एकं रूपं दत्तमस्ति। अवव्ययत्, अवव्ययताम्, अवव्ययन्, अवव्ययः, अवव्ययतम्, अवव्ययत, अवव्ययम्, अवव्ययाव, अवव्ययाम। आत्मनेपदपक्षे अवव्ययत, अवव्ययेताम्, अवव्ययन्त, अवव्ययथाः, अवव्ययेथाम्, अवव्ययध्वम्, अवव्यये, अवव्ययावहि, अवव्ययामहि। ततः लृङि परस्मैपदपक्षे अव्यययिष्यत्, अव्यययिष्यताम्, अव्यययिष्यन्, अव्यययिष्यः, अव्यययिष्यतम्, अव्यययिष्यत, अव्यययिष्यम्, अव्यययिष्याव, अव्यययिष्याम। आत्मनेपदपक्षे अव्यययिष्यत, अव्यययिष्येताम्, अव्यययिष्यन्त, अव्यययिष्यथाः, अव्यययिष्येथाम्, अव्यययिष्यध्वम्, अव्यययिष्ये, अव्यययिष्यावहि, अव्यययिष्यामहि इति इमानि अत्र रूपाणि भवन्ति।
अग्रे धातुः भवति रूपक्रियायाम्। अग्रे कथयति रूपस्य दर्शनं करणं वा रूपक्रिया इत्युच्यते। अतः णिचि अलोपे च सति रूपी इति अत्र धातुः भवति। अस्य लटिपरस्मैपदपक्षे रूपयति रूपयतः रूपयन्ति रूपयसि रूपयथः रूपयथ रूपयामि रूपयावः रूपयामः। आत्मनेपदपक्षे रूपयते रूपयेते रूपयन्ते रूपयसे रूपयेथे रूपयध्वे रूपये रूपयावहे रूपयामहे। लिटिपरस्मैपदपक्षे रूपयाञ्चकार रूपयाञ्चक्रतुः रूपयाञ्चक्रुः रूपयाञ्चकर्थ रूपयाञ्चक्रतुः रूपयाञ्चक्रः रूपयाञ्चकार रूपयाञ्चक्र रूपयाञ्चकृ रूपयाञ्चकृम। भुविलिटि रूपयां बभूव रूपयां बभूवतुः रूपयां बभूवुः रूपयां बभूविध रूपयां बभूवथुः रूपयां बभूव रूपयां बभूव रूपयां बभूविव रूपयां बभूविम। असिलिटि रूपयामास रूपयामासतुः रूपयामासुः रूपयामासिथ रूपयामासथुः रूपयामास रूपयामास रूपयामासिव रूपयामासिम। आत्मनेपदपक्षे रूपयाञ्चक्रे रूपयाञ्चक्राते रूपयाञ्चक्रिरे रूपयाञ्चकृषे रूपयाञ्चक्राथे रूपयाञ्चकृड्वे रूपयाञ्चक्रे रूपयाञ्चकृभे रूपयाञ्चकृमहे। लुटि परस्मैपदपक्षे रूपयिता रूपयितारो रूपयितारः रूपयितासि रूपयितास्थः रूपयितास्थ रूपयितास्मे रूपयितास्वः रूपयितास्मः। आत्मनेपदपक्षे रूपयिता रूपयितारो रूपयितारः रूपयितासे रूपयितासाथे रूपयिताध्वे रूपयिताहे रूपयितास्वहे रूपयितास्महे। ततः लृटिपरस्मैपदपक्षे रूपयिष्यति रूपयिष्यतः रूपयिष्यन्ति रूपयिष्यसि रूपयिष्यथः रूपयिष्यथ रूपयिष्यामि रूपयिष्यावः रूपयिष्यामः। आत्मनेपदपक्षे रूपयिष्यते रूपयिष्येते रूपयिष्यन्ते रूपयिष्यसे रूपयिष्येथे रूपयिष्यध्वे रूपयिष्ये रूपयिष्यावहे रूपयिष्यामहे। लोटिपरस्मैपदपक्षे रूपयतां रूपयतु रूपयतात् रूपयतां रूपयन्तु रूपय रूपयतात् रूपयतं रूपयत रूपयाणि रूपयाव रूपयामः। आत्मनेपदपक्षे रूपयतां रूपयेतां रूपयन्तां रूपयस्व रूपयेथां रूपयध्वं रूपयस्व रूपयेथां क्षन्तव्यः पुनः वदामि रूपयतां रूपयेतां रूपयन्तां रूपयस्व रूपयेथां रूपयध्वं रूपयै रूपयावहै रूपयामहै। ततः लङि परस्मैपदपक्षे अरूपयत् अरूपयताम् अरूपयन् अरूपयः अरूपयतम् अरूपयत अरूपयम् अरूपयाव अरूपयामः। आत्मनेपदपक्षे अरूपयता अरूपयेताम् अरूपयन्त अरूपयथाः अरूपयथाम् अरूपयध्वम् अरूपये अरूपयावहि अरूपयामहि। ततः विधिलिङि परस्मैपदपक्षे रूपयेत् रूपयेतां रूपयेयुः रूपयेः रूपयेतं रूपयेत रूपयेयं रूपयेव रूपयेम। आत्मनेपदपक्षे रूपयेत रूपयेयातां रूपयेरन् रूपयेथाः रूपयेयाथां रूपयेध्वं रूपयेय रूपयेवहि रूपयेमहि। आशीलिङि परस्मैपदपक्षे रूप्याद् रूप्यास्तां रूप्यासुः रूप्याः रूप्यास्तं रूप्यास्त रूप्यासं रूप्यास्व रूप्यास्म। आत्मनेपदपक्षे रूपयीषीष्ट रूपयीषीयास्तां रूपयीषीरन् रूपयीषीष्ठाः रूपयीषीयास्थां रूपयीषीढ्वं रूपयीषीय रूपयीषीवहि रूपयीषीमहि इति आशीलिङि। लुङि परस्मैपदपक्षे अरुरूपताम् अरुरूपन् अरुरूपः अरुरूपतम् अरुरूपत अरुरूपम् अरुरूपाव अरुरूपामः। आत्मनेपदपक्षे अरुरूपत अरुरूपेताम् अरुरूपन्त अरुरूपथाः अरुरूपेथाम् अरुरूपध्वम् अरुरूपे अरुरूपावहि अरुरूपामहि। ततः लृङि परस्मैपदपक्षे अरूपयिष्यत् अरूपयिष्यताम् अरूपयिष्यन् अरूपयिष्यः अरूपयिष्यतम् अरूपयिष्यत अरूपयिष्यम् अरूपयिष्याव अरूपयिष्यामः। आत्मनेपदपक्षे अरूपयिष्यत अरूपयिष्येताम् अरूपयिष्यन्त अरूपयिष्यथाः अरूपयिष्येथाम् अरूपयिष्यध्वम् अरूपयिष्ये अरूपयिष्यावहि अरूपयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे धातुः भवति
छेदद्वैधीकरणे द्वैधीकरणार्थकः भवति अयं धातुः। अग्रे लुङः एकं रूपमपि मूले उक्तम् अस्ति अचिच्छेदत् इति। अस्य रूपाणि वदामः। तत्र णिचि अपि च अलोपे सति छेदी इति धातुः भवति। अस्य लटि परस्मैपदपक्षे छेदयति छेदयतः छेदयन्ति छेदयसि छेदयथः छेदयथ छेदयामि छेदयावः छेदयामः। आत्मनेपदपक्षे छेदयते छेदयेते छेदयन्ते छेदयसे छेदयथे छेदयध्वे छेदये छेदयावहे छेदयामहे। ततः लिटि परस्मैपदपक्षे छेदयाञ्चकार छेदयाञ्चक्रतुः छेदयाञ्चक्रुः छेदयाञ्चकर्थ छेदयाञ्चक्रतुः छेदयाञ्चक्र छेदयाञ्चकार छेदयाञ्चक्र छेदयाञ्चक्रुः छेदयाञ्चक्रिम। भुविलिटि छेदयां बभूव छेदयां बभूवतुः छेदयां बभूव नैव पुनः वदामि छेदयां बभूव छेदयां बभूवतुः छेदयां बभूवुः छेदयां बभूविथ छेदयां बभूवतुः छेदयां बभूव छेदयां बभूव छेदयां बभूविव छेदयां बभूविम। असिलिटि छेदयामास छेदयामासतुः छेदयामासुः छेदयामासिथ छेदयामासतुः छेदयामास छेदयामास छेदयामासिव छेदयामासिम। आत्मनेपदपक्षे छेदयाञ्चक्रे छेदयाञ्चक्राते छेदयाञ्चक्रिरे छेदयाञ्चक्रिषे छेदयाञ्चक्राथे छेदयाञ्चक्रिढ्वे छेदयाञ्चक्रे छेदयाञ्चक्रिवहे छेदयाञ्चक्रिमहे। ततः लुटि परस्मैपदपक्षे छेदयिता छेदयितारौ छेदयितारः छेदयितासि छेदयितास्थः छेदयितास्थः छेदयितास्मि छेदयितास्वः छेदयितास्मः। आत्मनेपदपक्षे छेदयिता छेदयितारौ छेदयितारः छेदयितासे छेदयितासाथे छेदयिताध्वे छेदयिताहे छेदयितास्वहे छेदयितास्महे। लृटि परस्मैपदपक्षे छेदयिष्यति छेदयिष्यतः छेदयिष्यन्ति छेदयिष्यसि छेदयिष्यथः छेदयिष्यथ छेदयिष्यामि छेदयिष्यावः छेदयिष्यामः। आत्मनेपदपक्षे छेदयिष्यते छेदयिष्येते छेदयिष्यन्ते छेदयिष्यसे छेदयिष्येथे छेदयिष्यध्वे छेदयिष्ये छेदयिष्यावहे छेदयिष्यामहे। लोटि परस्मैपदपक्षे छेदयतु छेदयतात् छेदयतां छेदयन्तु छेदय छेदयतात् छेदयतं छेदयत छेदयानि छेदयाव छेदयामः। आत्मनेपदपक्षे छेदयतां छेदयेतां छेदयन्तां छेदयस्व छेदयेथां छेदयध्वं छेदयै छेदयावहै छेदयामहै। ततः लङि परस्मैपदपक्षे अच्छेदयत् अच्छेदयताम् अच्छेदयन् अच्छेदयः अच्छेदयतम् अच्छेदयत अच्छेदयम् अच्छेदयाव अच्छेदयामः। आत्मनेपदपक्षे अच्छेदयत अच्छेदयेताम् अच्छेदयन्त एवम् अच्छेदयः अच्छेदयतम् अच्छेदयत अच्छेदयम् अच्छेदयाव अच्छेदयामः। विधिलिङ्गि परस्मैपदपक्षे छेदयेत् छेदयेतां छेदयेयुः छेदयेः छेदयेतं छेदयेत छेदयेयं छेदयेव छेदयेम। आत्मनेपदपक्षे छेदयेत छेदयेयातां छेदयेरन् छेदयेथाः छेदयेयाथां छेदयेध्वं छेदयेय छेदयेवहि छेदयेमहि। आशीलिङ्गि परस्मैपदपक्षे छेद्यात् छेद्यास्तां छेद्यासुः छेद्याः छेद्यास्तं छेद्यास्त छेद्यासं छेद्यास्व छेद्यास्म। आत्मनेपदपक्षे छेदयिषीष्ट छेदयिषीया छेदयिषीष्ट छेदयिषीयास्तां छेदयिषीढ्वं छेदयिषीय छेदयिषीवहि छेदयिषीमहि। नैव मध्यमपुरुषे छेदयिषीष्ठाः छेदयिषीयास्तां छेदयिषीढ्वं छेदयिषीय छेदयिषीवहि छेदयिषीमहि। ततः लुङि परस्मैपदपक्षे अचिच्छेदत् अचिच्छेदताम् अचिच्छेदन् अचिच्छेदः अचिच्छेदतम् अचिच्छेदत अचिच्छेदम् अचिच्छेदाव अचिच्छेदाम। आत्मनेपदपक्षे अचिच्छेदत अचिच्छेदेताम् अचिच्छेदन्त अचिच्छेदथाः अचिच्छेदेथाम् अचिच्छेदध्वम् अचिच्छेदे अचिच्छेदावहि अचिच्छेदामहि। लृङि परस्मैपदपक्षे अच्छेदयिष्यत् अच्छेदयिष्यताम् अच्छेदयिष्यन् अच्छेदयिष्यः अच्छेदयिष्यतम् अच्छेदयिष्यत अच्छेदयिष्यम् अच्छेदयिष्याव अच्छेदयिष्याम। इति लृङि च रूपाणि छेद इति धातोः भवन्ति। अग्रिमं छद इति धातुमादाय वयम् अग्रिमे पाठे रूपाणि वदिष्यामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्य अस्माकं क्रमे एषः 54 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भगवद्भ्यः।